इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। नरेन्द्रमोदिना अद्य कौशलदीक्षान्तसमारोहे आभासीयमाध्यमेन सम्बोधयता उक्तं यत् यदा युवशक्तिः सुदृढा भवति तदा एव देशस्य विकासः भवति। प्रधानमन्त्री कौशलविकासयोजनान्तर्गतं कोटिशः यूनाः प्रशिक्षिताः सन्ति। प्रधानमन्त्रिणा अद्य मध्याह्ने पिथौरागढ़ जनपदे 22,400,कोटिरूप्यकाणां विभिन्नविकासपरियोजनानाम् उद्घाटनं शिलान्यासञ्च विहितम्। रक्षामन्त्री राजनाथसिंहः देशद्वयोः स्वयूरोपयात्रावसानात् पूर्वं ह्यः परिसे इत्यत्र फ्रांसस्य रक्षामन्त्री सेबेस्टियन् लेकोर्नु इत्यनेन साकं 5तमं वार्षिकरक्षासंवादं विहितम्। इस्राएल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू एवं विपक्षिनेता बेनी गैंट्स इत्येताभ्यां संयुक्तरूपेण फिलिस्तीनी हमास आतंकवादी समूहं विरुध्य आपातकालीनः सर्वकारस्य घोषणा विहिता। अपि च क्रीडावार्तासु फिनलैंड वन्तायाम् आर्कटिक ओपन प्रतिस्पर्धायाः द्वितीयचक्रे पीवी सिन्धु प्रागुपान्त्यचक्रं प्राविशत्। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री श्रीनरेन्द्रमोदिना उक्तं यत् भारतं स्वयूनः शिक्षाकौशलयोः माध्यमेन नूतनावसराणां लाभाय सज्जितः वर्तते। श्रीमोदिना अद्य कौशलदीक्षान्तसमारोहे आभासीयमाध्यमेन सम्बोधयता उक्तं यत् यदा युवाशक्तिः सुदृढा भवति तदा एव देशस्य विकासः भवति। तेनोक्तं यत् देशे कौशलविकासस्य क्षेत्रं सातत्येन संवर्धयति। प्रधानमन्त्रिणा उक्तं नूतनराष्ट्रियशिक्षानीतिः 4 दशकानन्तरम् आगतम्। तेनोक्तं यत् सर्वकारः महती संख्यायां चिकित्सामहाविद्यालयेषु, भारतीयप्रौद्योगिकीसंस्थानेषु, भारतीयप्रबन्धनसंस्थानेषु, भारतीय औद्योगिकसंस्थानेषु च सदृशाः कौशलविकाससंस्थानां संस्थापनं करिष्यति। श्रीमोदिना प्रोदीरितं यत् प्रधानमन्त्री कौशलविकासयोजनान्तर्गतं कोटिशः यूनः प्रशिक्षिताः सन्ति। तेनोक्तं यत् जीविकोत्सर्जने पारम्परिकक्षेत्रान् सुदृढं करिष्यते। तेनोक्तं यत् G20 सम्मेलने ग्लोबल स्किल मैपिंग इत्यस्य सन्दर्भे भारतस्य प्रस्तावं स्वीकृतं जातम्। अनेन आगामि समये यूनां कृते वृत्त्यावसराः जायन्ते। प्रधानमन्त्रिणा उद्धृतं यत् प्रधानमन्त्री कौशलविकासयोजनया मूलस्तरे यूनां सुदृढीकरणं जातम्। प्रधानमन्त्रिणा उक्तं यत् भारतस्य अर्थव्यवस्था संवर्धनेन सममेव यूनां कृते नूतनावसराः उपलभ्यन्ते। शिक्षामन्त्री धर्मेन्द्रप्रधानेन कार्यक्रमावसरे उक्तं यत् दीक्षान्तसमारोहे 60,000,000 यावत् यूनां प्रमाणपत्राणि वितरितानि सन्ति। कौशलदीक्षान्तसमारोहस्य आयोजनं नवदिल्ल्यां समायोजितम्, यस्मिन् प्रतिष्ठितकौशलविकाससंस्थानां छात्राः भागं भजितवन्तः। एषु संस्थानेषु प्रधानमन्त्री कौशल केन्द्रः, औद्योगिकप्रशिक्षणसंस्थानः, स्किल इंडिया इंटरनेशनल सेंटर, जनशिक्षणसंस्थानश्च सम्मिलिताः सन्ति। प्रधानमन्त्री नरेन्द्र मोदी स्वीय एकदिवसात्मकयात्रायै अद्य प्रातः उत्तराखण्डस्य पिथौरागढ़ं सम्प्राप्तवान्। स्वीययात्रायाः समारम्भे श्रीमोदिना जोनिंगकोंगस्थे पार्वतीकुण्डे समर्चना विहिता। सममेव श्रीमोदिना शङ्खनादमपि कृतम्। एतदनन्तरं प्रधानमन्त्री गुञ्जीग्रामं सम्प्राप्तवान्, यत्र तेन क्षेत्रीयजनैः सहापि चर्चा विहिता। प्रधानमन्त्री श्रीमोदी गुञ्जी इत्यत्र भारत तिब्बत सैन्य आरक्षकैः, ITBP एवं सीमामार्गसङ्गठनेन BRO इत्येनापि सह संवादं साधितवान्। प्रधानमन्त्रिणा अद्य मध्याह्ने पिथौरागढ़ जनपदे 22,400 कोटिरूप्यकाणां विभिन्नविकासपरियोजनानां शिलान्यासम् उद्घाटनं च विहितम्। पिथौरागढ़े जनसभां सम्बोधयता तेन विश्वासः प्रकटितः यत् इदम् उत्तराखण्डस्य दशकं भविष्यति। सः आश्वासनं प्रदत्तवान् यत् उत्तराखण्डः विकासस्य नूतनसम्भावनाः सम्प्राप्स्यति। अतः पूर्वं प्रधानमन्त्री श्रीनरेन्द्र मोदी प्रातःकाले अलमोड़ायाः जागेश्वर मन्दिरे अपि पूजार्चनां कृतवान् आसीत्।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः देशद्वयोः स्वयूरोप यात्रावसानात् पूर्वं ह्यः पेरिसेत्यत्र फ्रांसस्य रक्षामन्त्री सेबेस्टियन् लेकोर्नो इत्यनेन साकं 5तमं वार्षिक रक्षासंवादं विहितम्। उभौ मन्त्रिणौ रक्षा औद्योगिक सहयोग संवर्धनाय उभयोः देशयोः आवंटितानां सैन्य संबंधानां क्षेत्रीय स्थितेः मूल्यांकन संबद्ध विषयेषु विस्तृतेन चर्चां कृतवन्तौ। रक्षामन्त्रालयेन ज्ञापितं यत् उभयोः देशयोः रक्षा उद्योगेषु सहयोगमपि सुदृढीकरणोपायेषु वार्तालापेन सममेव रक्षा परियोजनानाम् अपि समीक्षा विहिता। उभौ मन्त्रिणौ अंतरिक्ष साइबर आर्टिफिशियल इंटेलिजेंस इत्यादिषु महत्वपूर्ण विषयेषु सहयोगानां संभावनोपरि चर्चां कृतवन्तौ। बिहार राज्यस्य बक्सर जनपदे गतसायं नॉर्थ ईस्ट एक्सप्रेस रेल दुर्घटनायां रेल मन्त्रालयेन मृतकानां परिवारेभ्यः 10 लाख रूप्यकाणाम् अनुदानराशिः समुद्घोषिता। व्रणिताश्च 50,000 रूप्यकाणि प्राप्स्यन्ति। इदम् आनंद विहार इत्यतः प्रारभ्य असम राज्यस्य कामाख्यं प्रति गम्यमानम् आसीत्। अस्यां दुर्घटनायां 4 जनाः मृत्युमुपगताः, अन्ये शताधिकाः व्रणिताः सञ्जाताः। व्रणितानाम् उपचारः एम्स पटना राजधान्याः च विविध चिकित्सालयेषु जायमानः अस्ति। बिहारस्य मुख्यमंत्री नीतीश कुमारः समुद्घोषयत् यत् मृतकानां परिवारेभ्यः 4 लाख रूप्यकाणाम् अनुदान राशिः प्रदास्यते। श्रीकुमारः अवदत् यत् राज्य सर्वकारः व्रणितानाम् उपचारार्थं व्ययः स्वयमेव करिष्यति। अत्रावधौ प्रधानमन्त्री श्री नरेन्द्र मोदी इमां दुर्घटनाम् आलक्ष्य दुःखं व्यक्तीकृतवान्। एकस्मिन् सन्देशे तेन लिखितं यत् प्रभावितजनेभ्यः सर्वतोभावेन सर्वकारपक्षतः सहायताः प्रदास्यन्ते। इजराइल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहू एवं विपक्षी नेता बेनी गैंट्स इत्येताभ्यां संयुक्तरूपेण फिलिस्तीनी हमास आतंकवादी समूहं विरुध्य आपातकालीनः सर्वकारस्य घोषणा विहिता। एतस्मिन् प्रधानमन्त्री नेतन्याहू, विपक्षी नेता गैंट्स, वर्तमान रक्षामंत्री योव गैलेंट एवं पर्यवेक्षक सदस्यत्वेन इतोपि 2 शीर्षाधिकारिणौ सम्मिलितौ भविष्यतः। एतावता उभयपक्षयोः 300,200 जनाः मृत्युम् उपगताः सन्ति। अत्रावधौ अमेरिका देशस्य विदेशमन्त्री एंटनी ब्लिंकन इजराइल देशस्य प्रधानमन्त्रिणा नेतन्याहू इत्यनेन सहैव तत्रत्य वरिष्ठाधिकारिभिः सहापि मेलनं विधास्यति। अस्मिन् संघर्षे एतावता प्रायः 22 अमेरिकीयजनाः मृत्युम् उपगताः सन्ति। फिनलैंड वन्तायाम् आर्कटिक ओपन प्रतिस्पर्धायाः द्वितीयचक्रे पीवी सिन्धुः चीनस्य ताइपे कीवेन्चीसु इत्येतां 21-11-21-10 इत्यनेन पराजित्य प्रागुपान्त्यचक्रं प्राविशत्। महिला एकल प्रतिस्पर्धायाः द्वितीयस्पर्धायाम् आकर्षी कश्यप इत्येतस्याः प्रतिस्पर्धा चीनस्य वांग झीही इत्यनया सह भविष्यति। पुरुष एकल प्रतिस्पर्धायां रजत पदक विजेता किदाम्बी श्रीकान्तः जापानस्य कान्ता त्सुनेयामा इत्येतं सम्मुखीकरिष्यति। आईसीसी क्रिकेट विश्वचषक प्रतिस्पर्धायां लखनऊ क्रीडाङ्गणे ऑस्ट्रेलिया साउथ अफ्रीकयोः मध्ये क्रीडा सम्प्रति प्रचलति इति वार्ताः।